हन्ति कं कं दातयति कं दातयति हन्ति कम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णानि नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शास्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्यापो आपः न शोषयति मारुतः। अच्छेद्योऽयमदाह्योऽयम् अक्लेह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतः स्थाणुः अचलोऽयं सनातनः। अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। Vijay, will be continuing. Okay, 26th onwards, right? Yeah. You're in 26 now. You can start from 26. अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवा मृत्युः ध्रुवं जन्म मृतस्य च तस्मात् परिहार्येर्ते न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्त निधनान्येव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवचैनमन्य शृणोति श्रुत्वापेनं वेद न चैव कश्चित्। देहि नित्यमवद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्ममपि चावेक्ष्य न एकं पितुमर्हसि। Sorry, mine is 31 to 35. Okay. स्वधर्ममपि चावेक्ष्य न एकं पितुमर्हसि। धर्म्यार्थियुक्ताश्चेयन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारमपामृतं सुखी न क्षत्रिया पार्थ लभन्ते युद्धमिदृश्यम्। अतश्चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां संभावितस्य च कीर्ति मरणादतिरिच्यते। भयाद्रणादुपरतं मंस्यं ते त्वां महारथा येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। We'll do the first time, 36 to 50 today. Avacha vadamscha bahun. Who's going to, somebody, one of you, Jayasudha or Lakshmi ji, one of you can follow, please. Yes. Avacha vadamscha bahun. Avacha vadamscha bahun. Vadishyanti tavahitaha. Vadishyanti tavahitaha. Nindantastava samadhyam. Nindantastava samadhyam. Tato dukkataram nu kim. Tato dukkataram nu kim. Avachya vadamscha bahun vadishyanti tavahitaha. Avachya vadamscha bahun वदिष्यन्ति तवाहिताः। निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। अतो वा प्राप्स्यसि स्वर्गम्। हतो वा प्राप्स्यसि स्वर्गम्। जित्वा वा भोक्ष्यसे महीम्। जित्वा वा भोक्ष्यसे महीम्। अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम्। हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महीम्। तस्मादुत्तिष्ठ कौन्तेय। तस्मादुत्तिष्ठ कौन्तेय। युद्धाय कृतनिश्चयः। युद्धाय कृतनिश्चयः। तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। सुखदुःखे समे कृत्वा। सुखदुःखे समे कृत्वा। लाभालाभौ जयाजयौ। लाभालाभौ जयाजयौ। सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ। सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ। ततो युद्धाय युज्यस्व। ततो युद्धाय युज्यस्व। नैवं पापमवाप्स्यसि। नैवं पापमवाप्स्यसि। ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। एषा ते विहिता साङ्ख्ये। एषा ते विहिता साङ्ख्ये। बुद्धिर्योगे त्विमां शृणु। बुद्धिर्योगे त्विमां शृणु। एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु। एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ। बुद्ध्या युक्तो यया पार्थ। कर्मबन्धं प्रहास्यसि। कर्मबन्धं प्रहास्यसि। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं कर्मबन्धं बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। नेहाभिक्रमनाशोऽस्ति। नेहाभिक्रमनाशोऽस्ति। प्रत्यवायो न विद्यते। प्रत्यवायो न विद्यते। नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते। नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते। स्वल्पधर्मस्वल्पमभ्यस्य धर्मस्य। स्वल्पमप्यस्य धर्मस्य। त्रायते महतो भयात्। त्रायते महतो भयात्। स्वल्पमभ्यस्य धर्मस्य त्रायते महतो भयात्। स्वल्पमप्यस्य धर्मस्य। त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिः। व्यवसायात्मिका बुद्धिः। एकेह कुरु नन्दन। एकेह कुरु नन्दन। व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन। व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन। बहुशाखाह्यतन्ताश्च ह्यनन्ताश्च। बहुशाखाह्यनन्ताश्च। बुद्ध्यो व्यवसायिनां, something is not right. बुद्धयो व्यवसायिनां। बुद्धयो व्यवसायिनां। बुद्धयो व्यवसायिनां। बहुशाखाह्यनन्ताश्च बुद्धयो व्यवसायिनां। बहुशाखाह्यनन्ताश्च बुद्धयो व्यवसायिनां। यामिमां पुष्पितां वाचं। यामिमां पुष्पितां वाचं। प्रवदन्त्यविपश्चितः। प्रवदन्त्यविपश्चितः। यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः। यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः। वेदवादरता पार्थ। वेदवादरता पार्थ। नान्यदस्तीति वादिनः। नान्यदस्तीति वादिनः। वेदवादरता पार्थ नान्यदस्तीति वादिनः। वेदवादरता पार्थ नान्यदस्तीति वादिनः। कामात्मानः स्वर्गपराः। कामात्मानः स्वर्गपरा। जन्म कर्म फलप्रदाम्। जन्म कर्म फलप्रदाम्। कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदाम्। कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदाम्। क्रिया विशेषबहुलाम्। क्रिया विशेषबहुलाम्। भोगैश्वर्यगतिं प्रति। भोगैश्वर्यगतिं प्रति। क्रिया विशेषबहुलां भोगैश्वर्यगतिं प्रति। क्रिया विशेषबहुलां भोगैश्वर्यगतिं प्रति। भोगैश्वर्यप्रसक्तानां। भोगैश्वर्यप्रसक्तानां। तयापहृतचेतसां। भोगैश्वर्यप्रसक्तानां तयापहृतचेतसाम्। भोगैश्वर्यप्रसक्तानां तयापहृतचेतसाम्। व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। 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 त्रैगुण्यविषया वेदा। त्रैगुण्यविषया वेदा। निस्त्रैगुण्यो भवार्जुन। निस्त्रैगुण्यो भवार्जुन। त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन। त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन। निर्द्वन्द्वो नित्यसत्त्वस्तः। निर्द्वन्द्वो नित्यसत्त्वस्तः। निर्योगक्षेम आत्मवान्। निर्योगक्षेम आत्मवान्। निर्द्वन्द्वो नित्यसत्त्वस्तः निर्योगक्षेम आत्मवान्। निर्द्वन्द्वो नित्यसत्त्वस्तः निर्योगक्षेम आत्मवान्। यावानर्थ उदपाने। यावानर्थ उदपाने। सर्वतः सम्प्लुतोदके। सर्वतः सम्प्लुतोदके। यावानर्थ उदपाने सर्वतः सम्प्लुतोदके। यावानर्थ उदपाने सर्वतः सम्प्लुतोदके। तावान् सर्वेषु वेदेषु। तावान् सर्वेषु वेदेषु। ब्राह्मणस्य विजानतः। ब्राह्मणस्य विजानतः। तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। कर्मण्येवाधिकारस्ते। कर्मण्येवाधिकारस्ते। मा फलेषु कदाचन। मा फलेषु कदाचन। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। मा कर्मफलहेतुर्भूः। मा कर्मफलहेतुर्भूः। मा ते सङ्गोऽस्त्वकर्मणि। मा ते सङ्गोऽस्त्वकर्मणि। मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि। मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि। योगस्थ कुरु कर्माणि। योगस्थः कुरु कर्माणि। सङ्गं त्यक्त्वा धनञ्जय। सङ्गं त्यक्त्वा धनञ्जय। योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय। योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय। सिद्ध्यसिद्ध्योः समो भूत्वा। सिद्ध्यसिद्ध्योः समो भूत्वा। समत्वं योग उच्यते। समत्वं योग उच्यते। सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते। सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते। दूरेण ह्यवरं कर्म। दूरेण ह्यवरं कर्म। बुद्धियोगो धनञ्जय। बुद्धियोगात् धनञ्जय। बुद्धियोगात् धनञ्जय। बुद्धियोगात् धनञ्जय। दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय। दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय। बुद्धौ शरणमन्विच्छ। बुद्धौ शरणमन्विच्छ। कृपणा फलहेतवः। कृपणा फलहेतवः। बुद्धौ शरणमन्विच्छ कृपणा फलहेतवः। बुद्धौ शरणमन्विच्छ कृपणा फलहेतवः। बुद्धियुक्तो जहातीह। बुद्धियुक्तो जहातीह। उभे सुकृतदुष्कृते। उभे सुकृतदुष्कृते। बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते। बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते। तस्माद्योगाय युज्यस्व। तस्माद्योगाय युज्यस्व। योगकर्मसु कौशलम्। योगः कर्मसु कौशलम्। तस्माद्योगाय युज्यस्व योगकर्मसु कौशलम्। तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्। ॐ श्री परमात्मने नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मङ्गलं भवतु। असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मा अमृतं गमय। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।